अथ 16 सर्गः। प्रशस्यतु प्रशस्तव्याम् सीताम् ताम् हरिपुङ्गवः गुणाभिरामम् रामम् च पुनश्चिन्तापरोऽभवत् समुहूर्तमिव ध्यात्वा बाष्पपर्याकुले क्षणः सीतामाश्रित्य तेजस्वी हनूमान् विललापः मान्या गुरुविनीतस्य लक्ष्मणस्य गुरुप्रिया यदि सीता हि दुःखार्ता कालो हि दुरतिक्रमः रामस्य व्यवसायज्ञा लक्ष्मणस्य च धीमतः नात्यर्थम् क्षुभ्यते देवी गङ्गेव जलदागमे तुल्यशीलवयोवृत्ताम् तुल्याभिजनलक्षणाम् राघवोऽर्हति वैदेहीम् तम् चेयमसि ते क्षणा तान् दृष्ट्वा नवहेमाभाम् लोककान्तामिव श्रियम् जगाम मनसा रामम् वचनम् चेदमब्रवीत् अस्या हेतोर्विशालाक्ष्या हतो वाली महाबलः रावणप्रतिमो वीर्ये कबन्धश्च निपातितः विराधश्च हतः सङ्ख्ये राक्षसो भीमविक्रमः वने रामेण विक्रम्य महेन्द्रेणेव शम्बरः 14 सहस्राणि रक्षसाम् भीमकर्मणा निहतानि जनस्थाने शरैरग्निशिखोपमैः खरश्च निहतः सङ्ख्ये त्रिशिराश्च निपातितः दूषणश्च महातेजा रामेण विदितात्मना ऐश्वर्यम् वानराणाम् च दुर्लभम् वालिपालितम् अस्या निमित्ते सुग्रीवः प्राप्तवान् लोकविश्रुतः सागरश्च मया क्रान्तः श्रीमान्नदनदीपतिः अस्या हेतोर्विशालाक्ष्याः पुरी चेयम् निरीक्षिता यदि रामः समुद्रान्ताम् मेदिनीम् परिवर्तयेत् अस्याः कृते जगच्चापि युक्तमित्येव मे मतिः राज्यम् वा 3 लोकेषु सीता वा जनकात्मजा त्रैलोक्यराज्यम् सकलम् सीतायानाप्नुयात् कला इयम् साधर्मशीलस्य जनकस्य महात्मनः सुता मैथिलराजस्य सीता भर्तृदृढव्रता उत्थिता मेदिनीम् भित्त्वा क्षेत्रे हलमुखक्षते पद्मरेणुनिभैः कीर्णा शुभैः केदारपांसुभिः विक्रान्तस्यार्यशीलस्य संयुगेष्वनिवर्तिनः स्नुषा दशरथस्यैषा ज्येष्ठा राज्ञो यशस्विनी धर्मज्ञस्य कृतज्ञस्य रामस्य विदितात्मनः इयम् सादयिता भार्या राक्षसी वशमागता सर्वान् भोगान् परित्यज्य भर्तृस्नेहबलात्कृता अचिन्तयित्वा कष्टानि प्रविष्टा निर्जनम् वनम् सन्तुष्टा फलमूलेन भर्तृशुश्रूषणापरा या पराम् भजते प्रीतिम् वनेऽपि भवने यथा सेयम् कनकवर्णाङ्गी नित्यम् सुस्मितभाषिणी सहते यातनामेतामनर्थानामभागिनी इमाम् तु शीलसम्पन्नाम् द्रष्टुमिच्छति राघवः रावणेन प्रमथिताम् प्रपामिव पिपासितः अस्या नूनम् पुनर्लाभाद्राघवः प्रीतिमेष्यति राजा राज्यपरिभ्रष्टः पुनः प्राप्येव मेदिनीम् कामभोगैः परित्यक्ता हीना बन्धुजनेन च धारयत्यात्मनो देहम् तत्समागमकाङ्क्षिणी नैषा पश्यति राक्षस्यो नेमान् पुष्पफलद्रुमान् एकस्थहृदया नूनम् राममेवानुपश्यति भर्ता रामपरम् नार्याः शोभनम् भूषणादपि एषा हि रहिता तेन शोभनार्हा न शोभते दुष्करम् कुरुते रामो हीनो यदनया प्रभुः धारयत्यात्मनो देहम् न दुःखेनावसीदति इमामसितकेशान्ताम् शतपत्रनिभेक्षणाम् सुखार्हाम् दुःखिताम् ज्ञात्वा ममापि व्यथितम् मनः क्षितिक्षमा पुष्करसन्निभा क्षीया रक्षिता राघवलक्ष्मणाभ्याम् सा राक्षसीभिर्विकृते क्षणाभिः संरक्ष्यते सम्प्रति वृक्षमूले
हिमहतनलिनीव नष्टशोभाव्यसनपरम्परया निपीड्यमाना सहचररहितेव चक्रवाकी जनकसुता कृपणाम् दशाम् प्रपन्ना अस्या हि पुष्पावनताग्रशाखाः शोकम् दृढम् वै जनयन्त्यशोकाः हिमव्यपायेन च शीतरश्मिरभ्युत्थितो नैकसहस्ररश्मिः इत्येवमर्थम् कपिरन्ववेक्ष्य सीतेयमित्येव तु जातबुद्धिः संश्रित्य तस्मिन्निशसादवृक्षे बलीहरीणामृषभस्तरस्वी इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 16 सर्गः।